श्रीगणेशाय नमः। अथ श्री संकटनाशन गणेश स्तोत्र। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेद गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री गणपति अथर्वशीर्षा। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूं। गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रिद्धाम् एतत्तव मनुस्वरूपं। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं। नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्रीच्छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं
रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवस्कृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। अथ श्री गणपति रक्षा कवच गीताम्। पार्वतीयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रेममूर्तिं कामपूर्तिं चराचरहृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् दिव्यतेजं कविराजं योगीजनात्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च बल्लालेश्वरम् अस्ति वरदविनायकं पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् तरुणी लभते वरं च
प्रीत्यार्थी लभते प्रेमं विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन कृष्णदासः भजति त्वाम्। अथ श्री बुध स्तोत्र। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातम् आश्रितार्तिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। अथ श्री पुरुषोत्तम शरणागति स्तोत्रम्। नमामि पुरुषोत्तमं परं ब्रह्म सनातनं शरणागतवत्सलं भक्तानुग्रहकारकं गोलोकधामनिलयं राधाप्राणाधिकप्रियं वृन्दावनविहारिणं वन्देऽहं करुणानिधिं दीनार्तिभयसंहर्तारं संसारार्णवतारकं नमामि माधवं देवं सर्वलोकैकनायकं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधिसङ्कटा तं वन्दे पुरुषश्रेष्ठं भक्तचिन्तामणिं हरिं रासमण्डलमध्ये तु राजमानं मनोहरं वेणुनादरतं शान्तं वन्दे राधिकया सह कालकर्मस्वभावानां नियन्तारमनामयं सर्वाधारं निराभासं प्रणमामि जनार्दनं त्वमेव माता मे नाथ त्वमेव शरणं प्रभो त्वमेव रक्षकः स्वामी त्वमेव परमं पदम् अनाथनाथ दया सिन्धो कृपां कुरु ममोपरि कामक्रोधभयाद्धूरात् पाहि मां पुरुषोत्तम भवबन्धविनिर्मुक्तिं भक्तिं चाचलामि मां देहि मे कमलाकान्त सर्वपापप्रणाशन यत्र यत्र स्थितो भक्तस्त्वन्नामस्मरणे रतः तत्र तिष्ठसि देवेश सत्यं सत्यं न संशयः इदं शरण्यस्तोत्रं वै पुरुषोत्तमनिर्मितं यः पठेत् श्रद्धया नित्यं हरिभक्तिं स विन्दति। अथ श्री सप्तश्लोकी गीता। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति
कविं पुराणम् अनुशासितारम् अणोरणीयं समनुस्मरिद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। श्री गणपति बुधदेव पुरुषोत्तम देवार्पणमस्तु। अथ श्री संकटनाशन गणेश स्तोत्र। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री गणपति अथर्वशीर्षा। हरिः ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूप गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रिद्धां
एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्रीच्छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवस्कृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधियानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। अथ श्री गणपति रक्षा कवच गीताम्। पार्वतीयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रेममूर्तिं कामपूर्तिं चराचरहृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् दिव्यतेजं कविराजं
योगी जनात्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च बल्लालेश्वरम् अस्ति वरदविनायकं पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमं विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन कृष्णदासः भजति त्वाम् अथ श्री बुध स्तोत्र पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातम् आश्रितार्तिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् अथ श्री पुरुषोत्तम शरणागति स्तोत्रम् नमामि पुरुषोत्तमं परं ब्रह्म सनातनं शरणागतवत्सलं भक्तानुग्रहकारकं गोलोकधामनिलयं राधाप्राणाधिकप्रियं वृन्दावनविहारिणं वन्देऽहं करुणानिधिं दीनार्तिभयसंहर्तारं संसारार्णवतारकं नमामि माधवं देवं सर्वलोकैकनायकं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधिसङ्कटा तं वन्दे पुरुषश्रेष्ठं भक्तचिन्तामणिं हरिं रासमण्डलमध्ये तु राजमानं मनोहरं वेणुनादरतं शान्तं वन्दे राधिकया सह कालकर्मस्वभावानां नियन्तारमनामयं सर्वाधारं निराभासं प्रणमामि जनार्दनं त्वमेव माता मे नाथ त्वमेव शरणं प्रभो त्वमेव रक्षकः स्वामी त्वमेव परमं पदम् अनाथनाथ दया सिन्धो कृपां कुरु ममोपरि कामक्रोधभयाद्धूरात् पाहि मां पुरुषोत्तम भवबन्धविनिर्मुक्तिं भक्तिं चाचलामि मां देहि मे कमलाकान्त सर्वपापप्रणाशन यत्र यत्र स्थितो भक्तस्त्वन्नामस्मरणे रतः तत्र तिष्ठसि देवेश सत्यं सत्यं न संशयः
इदं शरण्यस्तोत्रं वै पुरुषोत्तमनिर्मितं यः पठेत् श्रद्धया नित्यं हरिभक्तिं स विन्दति। अथ श्री सप्तश्लोकी गीता। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च। रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। कविं पुराणम् अनुशासितारम् अणोरणीयं समनुस्मरिद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहम्। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु। मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। श्री गणपति बुधदेव पुरुषोत्तम देवार्पणमस्तु। अथ श्री संकटनाशन गणेश स्तोत्र। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेद गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री गणपति अथर्वशीर्षा। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अव त्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति।
त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रिद्धाम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्रीच्छन्दः गणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्या वर्णं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। अथ श्री गणपति रक्षा कवच गीताम्। पार्वतीयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं हे गजानन गिरिजानन्दन
रक्ष मां देव रक्ष माम् एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रेममूर्तिं कामपूर्तिं चराचरहृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् दिव्यतेजं कविराजं योगीजनात्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च बल्लालेश्वरम् अस्ति वरदविनायकं पंचमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमं विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन कृष्णदासः भजति त्वाम् अथ श्री बुध स्तोत्र पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातम् आश्रितार्तिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात् अथ श्री पुरुषोत्तम शरणागति स्तोत्रम् नमामि पुरुषोत्तमं परं ब्रह्म सनातनं शरणागतवत्सलं भक्तानुग्रहकारकं गोलोकधामनिलयं राधाप्राणाधिकप्रियं वृन्दावनविहारिणं वन्देऽहं करुणानिधिं दीनार्तिभयसंहर्तारं संसारार्णवतारकं नमामि माधवं देवं सर्वलोकैकनायकं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधिसङ्कटा तं वन्दे पुरुषश्रेष्ठं भक्तचिन्तामणिं हरिं रासमण्डलमध्ये तु राजमानं मनोहरं वेणुनादरतं शान्तं वन्दे राधिकया सह कालकर्मस्वभावानां
नियन्तारमनामयं सर्वाधारं निराभासं प्रणमामि जनार्दनं। त्वमेव माता मे नाथ त्वमेव शरणं प्रभो त्वमेव रक्षकः स्वामी त्वमेव परमं पदम्। अनाथनाथ दया सिन्धो कृपां कुरु ममोपरि कामक्रोधभयाद्धूरात् पाहि मां पुरुषोत्तम। भवबन्धविनिर्मुक्तिं भक्तिं चाचलामि मां देहि मे कमलाकान्त सर्वपापप्रणाशन। यत्र यत्र स्थितो भक्तस्त्वन्नामस्मरणे रतः तत्र तिष्ठसि देवेश सत्यं सत्यं न संशयः। इदं शरण्यस्तोत्रं वै पुरुषोत्तमनिर्मितं यः पठेत् श्रद्धया नित्यं हरिभक्तिं स विन्दति। अथ श्री सप्तश्लोकी गीता। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिम्। स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः। सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। कविं पुराणम् अनुशासितारम् अणोरणीयं समनुस्मरिद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम्। छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं। मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। श्रीगणपति बुधदेव पुरुषोत्तम देवार्पणमस्तु। अथ श्री संकटनाशन गणेश स्तोत्र। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेद गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री गणपति अथर्वशीर्षा। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम्
अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरोम् गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रिद्धाम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्रीच्छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवस्कृतं पापं नाशयति प्रातरधियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्या वर्णं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग् ग्राहयित्वा सूर्यवर्चस्वी भवति
सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महाप्रत्यवायात् प्रमुच्यते। स सर्वविद्भवति, स सर्वविद्भवति य एवं वेद इत्युपनिषत्। अथ श्री गणपति रक्षा कवच गीताम्। पार्वतीयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रेममूर्तिं कामपूर्तिं चराचरहृदस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं। प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। दिव्यतेजं कविराजं योगीजनात्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च बल्लालेश्वरम् अस्ति वरदविनायकं। पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमं विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम्। अर्थार्थी लभते अर्थं च कामार्थी लभते कामम्। हे गजानन गिरिजानन्दन कृष्णदासः भजति त्वाम्। अथ श्री बुध स्तोत्र। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः। सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये। बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये। आत्रेयगोत्रसञ्जातम् आश्रितार्तिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये। कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे। मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं मृगाङ्कतनयं भजे। चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं। पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे। बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। अथ श्री पुरुषोत्तम शरणागति स्तोत्रम्। नमामि पुरुषोत्तमं परं ब्रह्म सनातनं शरणागतवत्सलं भक्तानुग्रहकारकं
गोलोकधामनिलयं राधाप्राणाधिकप्रियं वृन्दावनविहारिणं वन्देऽहं करुणानिधिं दीनार्तिभयसंहर्तारं संसारार्णवतारकं नमामि माधवं देवं सर्वलोकैकनायकं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधिसङ्कटा तं वन्दे पुरुषश्रेष्ठं भक्तचिन्तामणिं हरिं रासमण्डलमध्ये तु राजमानं मनोहरं वेणुनादरतं शान्तं वन्दे राधिकया सह कालकर्मस्वभावानां नियन्तारमनामयं सर्वाधारं निराभासं प्रणमामि जनार्दनं त्वमेव माता मे नाथ त्वमेव शरणं प्रभो त्वमेव रक्षकः स्वामी त्वमेव परमं पदम् अनाथनाथ दया सिन्धो कृपां कुरु ममोपरि कामक्रोधभयाद्धूरात् पाहि मां पुरुषोत्तम भवबन्धविनिर्मुक्तिं भक्तिं चाचलामि मां देहि मे कमलाकान्त सर्वपापप्रणाशन यत्र यत्र स्थितो भक्तस्त्वन्नामस्मरणे रतः तत्र तिष्ठसि देवेश सत्यं सत्यं न संशयः इदं शरण्यस्तोत्रं वै पुरुषोत्तमनिर्मितं यः पठेत् श्रद्धया नित्यं हरिभक्तिं स विन्दति। अथ श्री सप्तश्लोकी गीता। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति कविं पुराणम् अनुशासितारम् अणोरणीयं समनुस्मरिद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। श्रीगणपति बुधदेव पुरुषोत्तम देवार्पणमस्तु। अथ श्री संकटनाशन गणेश स्तोत्र। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः
अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। अथ श्री गणपति अथर्वशीर्षा। हरिः ॐ। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिस्तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितां तारेण रिद्धाम् एतत्तव मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निश्चिद्गायत्रीच्छन्दः गणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। एतदथर्वशीर्षं योधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवस्कृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापः अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदमथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममधीते
तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनस्नं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्या वर्णं विद्यान् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत्। अथ श्री गणपति रक्षा कवच गीताम्। पार्वतीयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रेममूर्तिं कामपूर्तिं चराचरहृदस्पन्दनं मन्त्रमुग्धं पापदग्धं अग्रपूज्य देववन्दनं प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् दिव्यतेजं कविराजं योगीजनात्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च बल्लालेश्वरम् अस्ति वरदविनायकं पंचमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम् तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमं विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम् हे गजानन गिरिजानन्दन कृष्णदासः भजति त्वाम्। अथ श्री बुध स्तोत्र। पीताम्बरः पीतवपुः पीतध्वजरथस्थितः पीयूषरश्मितनयः पातु मां सर्वदा बुधः सिंहवाहं सिद्धनुतं सौम्यं सौम्यगुणान्वितं सोमसूनुं सुराराध्यं सर्वदं सौम्यमाश्रये बुधं बुद्धिप्रदातारं बाणबाणासनोज्ज्वलं भद्रप्रदं भीतिहरं भक्तपालनमाश्रये आत्रेयगोत्रसञ्जातम् आश्रितार्तिनिवारणम् आदितेयकुलाराध्यम् आशुसिद्धिदमाश्रये कलानिधितनुजातं करुणारसवारिधिं कल्याणदायिनं नित्यं कन्यारास्यधिपं भजे मन्दस्मितमुखाम्भोजं मन्मथायुतसुन्दरं मिथुनाधीशमनघं
मृगाङ्कतनयं भजे चतुर्भुजं चारुरूपं चराचरजगत्प्रभुं चर्मखड्गधरं वन्दे चन्द्रग्रहतनुभवं पञ्चास्यवाहनगतं पञ्चपातकनाशनं पीतगन्धं पीतमाल्यं बुधं बुधनुतं भजे बुधस्तोत्रमिदं गुह्यं वसिष्ठेनोदितं पुरा यः पठेत् शृणुयाद्वापि सर्वाभीष्टमवाप्नुयात्। अथ श्री पुरुषोत्तम शरणागति स्तोत्रम्। नमामि पुरुषोत्तमं परं ब्रह्म सनातनं शरणागतवत्सलं भक्तानुग्रहकारकं गोलोकधामनिलयं राधाप्राणाधिकप्रियं वृन्दावनविहारिणं वन्देऽहं करुणानिधिं दीनार्तिभयसंहर्तारं संसारार्णवतारकं नमामि माधवं देवं सर्वलोकैकनायकं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधिसङ्कटा तं वन्दे पुरुषश्रेष्ठं भक्तचिन्तामणिं हरिं रासमण्डलमध्ये तु राजमानं मनोहरं वेणुनादरतं शान्तं वन्दे राधिकया सह कालकर्मस्वभावानां नियन्तारमनामयं सर्वाधारं निराभासं प्रणमामि जनार्दनं त्वमेव माता मे नाथ त्वमेव शरणं प्रभो त्वमेव रक्षकः स्वामी त्वमेव परमं पदम् अनाथनाथ दया सिन्धो कृपां कुरु ममोपरि कामक्रोधभयाद्धूरात् पाहि मां पुरुषोत्तम भवबन्धविनिर्मुक्तिं भक्तिं चाचलामि मां देहि मे कमलाकान्त सर्वपापप्रणाशन यत्र यत्र स्थितो भक्तस्त्वन्नामस्मरणे रतः तत्र तिष्ठसि देवेश सत्यं सत्यं न संशयः इदं शरण्यस्तोत्रं वै पुरुषोत्तमनिर्मितं यः पठेत् श्रद्धया नित्यं हरिभक्तिं स विन्दति। अथ श्री सप्तश्लोकी गीता। ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं स्थाने हृषीकेश तव प्रकीर्त्या जगत्प्रहृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घाः सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति कविं पुराणम् अनुशासितारम् अणोरणीयं समनुस्मरिद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेव चाहं मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामे वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः। श्री गणपति बुधदेव पुरुषोत्तम देवार्पणमस्तु।